ओम अघोरे एभ्यो तघोरे एभ्यो घोर घोर तरेभ्यः सर्वे एभ्यः सर्वे एभ्यो नमस्ते अस्तुतरूपेभ्यः स्वाहा ओम अघोरे एभ्यो तघोरे एभ्यो घोर घोर तरेभ्यः सर्वे एभ्यः सर्वे एभ्यो नमस्ते अस्तुतरूपेभ्यः स्वाहा ओम अघोरे एभ्यो तघोरे एभ्यो घोर घोर तरेभ्यः सर्वे एभ्यः सर्वे एभ्यो नमस्ते अस्तुतरूपेभ्यः स्वाहा ओम अघोरे एभ्यो तघोरे एभ्यो घोर घोर तरेभ्यः सर्वे एभ्यो नमस्ते अस्तुतरूपेभ्यः स्वाहा ओम अघोरे एभ्यो तघोरे एभ्यो घोर घोर तरेभ्यः सर्वे एभ्यो नमस्ते अस्तुतरूपेभ्यः स्वाहा ओम अघोरे एभ्यो तघोरे एभ्यो घोर घोर तरेभ्यः सर्वे एभ्यो नमस्ते अस्तुतरूपेभ्यः स्वाहा ओम अघोरे एभ्यो तघोरे एभ्यो घोर घोर तरेभ्यः सर्वे एभ्यो नमस्ते अस्तुतरूपेभ्यः स्वाहा ओम अघोरे एभ्यो तघोरे एभ्यो घोर घोर तरेभ्यः सर्वे एभ्यो नमस्ते अस्तुतरूपेभ्यः स्वाहा ओम अघोरे एभ्यो तघोरे एभ्यो घोर घोर तरेभ्यः सर्वे एभ्यो नमस्ते अस्तुतरूपेभ्यः स्वाहा ओम अघोरे एभ्यो तघोरे एभ्यो घोर घोर तरेभ्यः सर्वे एभ्यो नमस्ते अस्तुतरूपेभ्यः स्वाहा ओम अघोरे एभ्यो तघोरे एभ्यो घोर घोर तरेभ्यः सर्वे एभ्यो नमस्ते अस्तुतरूपेभ्यः स्वाहा ओम अघोरे एभ्यो तघोरे एभ्यो घोर घोर तरेभ्यः सर्वे एभ्यो नमस्ते अस्तुतरूपेभ्यः स्वाहा ओम अघोरे एभ्यो तघोरे एभ्यो घोर घोर तरेभ्यः सर्वे एभ्यो नमस्ते अस्तुतरूपेभ्यः स्वाहा ओम अघोरे एभ्यो तघोरे एभ्यो घोर घोर तरेभ्यः सर्वे एभ्यो नमस्ते अस्तुतरूपेभ्यः स्वाहा ओम अघोरे एभ्यो तघोरे एभ्यो घोर घोर तरेभ्यः सर्वे एभ्यो नमस्ते अस्तुतरूपेभ्यः स्वाहा ओम अघोरे एभ्यो तघोरे एभ्यो घोर घोर तरेभ्यः सर्वे एभ्यो नमस्ते अस्तुतरूपेभ्यः स्वाहा ओम अघोरे एभ्यो तघोरे एभ्यो घोर घोर तरेभ्यः सर्वे एभ्यो नमस्ते अस्तुतरूपेभ्यः स्वाहा ओम अघोरे एभ्यो तघोरे एभ्यो घोर घोर तरेभ्यः सर्वे एभ्यो नमस्ते अस्तुतरूपेभ्यः स्वाहा ओम अघोरे एभ्यो तघोरे एभ्यो घोर घोर तरेभ्यः सर्वे एभ्यो नमस्ते अस्तुतरूपेभ्यः स्वाहा ओम अघोरे एभ्यो तघोरे एभ्यो घोर घोर तरेभ्यः सर्वे एभ्यो नमस्ते अस्तुतरूपेभ्यः स्वाहा ओम अघोरे एभ्यो तघोरे एभ्यो घोर घोर तरेभ्यः सर्वे एभ्यो नमस्ते अस्तुतरूपेभ्यः स्वाहा ओम अघोरे एभ्यो तघोरे एभ्यो घोर घोर तरेभ्यः सर्वे एभ्यो नमस्ते अस्तुतरूपेभ्यः स्वाहा ओम अघोरे एभ्यो तघोरे एभ्यो घोर घोर तरेभ्यः सर्वे एभ्यो नमस्ते अस्तुतरूपेभ्यः स्वाहा ओम अघोरे एभ्यो तघोरे एभ्यो घोर घोर तरेभ्यः सर्वे एभ्यो नमस्ते अस्तुतरूपेभ्यः स्वाहा ओम अघोरे एभ्यो तघोरे एभ्यो घोर घोर तरेभ्यः सर्वे एभ्यो नमस्ते अस्तुतरूपेभ्यः स्वाहा ओम अघोरे एभ्यो तघोरे एभ्यो घोर घोर तरेभ्यः सर्वे एभ्यो नमस्ते अस्तुतरूपेभ्यः स्वाहा ओम अघोरे एभ्यो तघोरे एभ्यो घोर घोर तरेभ्यः सर्वे एभ्यो नमस्ते अस्तुतरूपेभ्यः स्वाहा ओम अघोरे एभ्यो तघोरे एभ्यो घोर घोर तरेभ्यः सर्वे एभ्यो नमस्ते अस्तुतरूपेभ्यः स्वाहा ओम अघोरे एभ्यो तघोरे एभ्यो घोर घोर तरेभ्यः सर्वे एभ्यो नमस्ते अस्तुतरूपेभ्यः स्वाहा ओम अघोरे एभ्यो तघोरे एभ्यो घोर घोर तरेभ्यः सर्वे एभ्यो नमस्ते अस्तुतरूपेभ्यः स्वाहा ओम अघोरे एभ्यो तघोरे एभ्यो घोर घोर तरेभ्यः सर्वे एभ्यो नमस्ते अस्तुतरूपेभ्यः स्वाहा ओम अघोरे एभ्यो तघोरे एभ्यो घोर घोर तरेभ्यः सर्वे एभ्यो नमस्ते अस्तुतरूपेभ्यः स्वाहा ओम अघोरे एभ्यो तघोरे एभ्यो घोर घोर तरेभ्यः सर्वे एभ्यो नमस्ते अस्तुतरूपेभ्यः स्वाहा ओम अघोरे एभ्यो तघोरे एभ्यो घोर घोर तरेभ्यः सर्वे एभ्यो नमस्ते अस्तुतरूपेभ्यः स्वाहा ओम अघोरे एभ्यो तघोरे एभ्यो घोर घोर तरेभ्यः सर्वे एभ्यो नमस्ते अस्तुतरूपेभ्यः स्वाहा ओम अघोरे एभ्यो तघोरे एभ्यो घोर घोर तरेभ्यः सर्वे एभ्यो नमस्ते अस्तुतरूपेभ्यः स्वाहा ओम अघोरे एभ्यो तघोरे एभ्यो घोर घोर तरेभ्यः सर्वे एभ्यो नमस्ते अस्तुतरूपेभ्यः स्वाहा ओम अघोरे एभ्यो तघोरे एभ्यो घोर घोर तरेभ्यः सर्वे एभ्यो नमस्ते अस्तुतरूपेभ्यः स्वाहा भैया को अघोरे एभ्यो तघोरे एभ्यो घोर घोर तरेभ्यः सर्वे एभ्यो नमस्ते अस्तुतरूपेभ्यः स्वाहा अड़गुचो अघोरे एभ्यो तघोरे एभ्यो घोर घोर तरेभ्यः मध्य के लिए तुम फर्स्ट ईयर वाला निकालो सर्वे एभ्यो नमस्ते अस्तुतरूपेभ्यः स्वाहा ओम अघोरे एभ्यो तघोरे एभ्यो घोर घोर तरेभ्यः सर्वे एभ्यो नमस्ते अस्तुतरूपेभ्यः स्वाहा ओम अघोरे एभ्यो तघोरे एभ्यो घोर घोर तरेभ्यः सर्वे एभ्यो नमस्ते अस्तुतरूपेभ्यः स्वाहा ओम अघोरे एभ्यो तघोरे एभ्यो घोर घोर तरेभ्यः
सर्वे एभ्यो नमस्ते गुरुभ्यो स्वाहा ओम अघोरे एभ्यो तोरे घोर घोरतरेभ्यः सर्वे एभ्यो नमस्ते अस्तु रूपेभ्यः स्वाहा ओम अघोरे एभ्यो तघोरे एभ्यो घोर घोरतरेभ्यः सर्वे एभ्यो नमस्ते रूपेभ्यः स्वाहा ओम अघोरे एभ्यो तघोरे एभ्यो घोर घोरतरेभ्यः सर्वे एभ्यो नमस्ते रूपेभ्यः स्वाहा ओम अघोरे एभ्यो तघोरे एभ्यो घोर घोरतरेभ्यः सर्वे एभ्यो नमस्ते रूपेभ्यः स्वाहा ओम अघोरे एभ्यो तघोरे एभ्यो घोर घोरतरेभ्यः सर्वे एभ्यो नमस्ते रूपेभ्यः स्वाहा ओम अघोरे एभ्यो तघोरे एभ्यो घोर घोरतरेभ्यः सर्वे एभ्यो नमस्ते रूपेभ्यः स्वाहा ओम अघोरे एभ्यो तघोरे एभ्यो घोर घोरतरेभ्यः सर्वे एभ्यो नमस्ते रूपेभ्यः स्वाहा ओम अघोरे एभ्यो तघोरे एभ्यो घोर घोरतरेभ्यः सर्वे एभ्यो नमस्ते रूपेभ्यः स्वाहा ओम अघोरे एभ्यो तघोरे एभ्यो घोर घोरतरेभ्यः सर्वे एभ्यो नमस्ते रूपेभ्यः स्वाहा ओम अघोरे एभ्यो तघोरे एभ्यो घोर घोरतरेभ्यः सर्वे एभ्यो नमस्ते रूपेभ्यः स्वाहा ओम अघोरे एभ्यो तघोरे एभ्यो घोर घोरतरेभ्यः सर्वे एभ्यो नमस्ते रूपेभ्यः स्वाहा ओम अघोरे एभ्यो तघोरे एभ्यो घोर घोरतरेभ्यः सर्वे एभ्यो नमस्ते रूपेभ्यः स्वाहा ओम अघोरे एभ्यो तघोरे एभ्यो घोर घोरतरेभ्यः सर्वे एभ्यो नमस्ते रूपेभ्यः स्वाहा ओम अघोरे एभ्यो तघोरे एभ्यो घोर घोरतरेभ्यः सर्वे एभ्यो नमस्ते रूपेभ्यः स्वाहा ओम अघोरे एभ्यो घोर घोरतरेभ्यः सर्वे एभ्यो नमस्ते रूपेभ्यः स्वाहा ओम अघोरे एभ्यो तघोरे एभ्यो घोर घोरतरेभ्यः सर्वे एभ्यो नमस्ते रूपेभ्यः स्वाहा ओम अघोरे एभ्यो तघोरे एभ्यो घोर घोरतरेभ्यः सर्वे एभ्यो नमस्ते रूपेभ्यः स्वाहा ओम अघोरे एभ्यो तघोरे एभ्यो घोर घोरतरेभ्यः सर्वे एभ्यो नमस्ते रूपेभ्यः स्वाहा ओम अघोरे एभ्यो तघोरे एभ्यो घोर घोरतरेभ्यः सर्वे एभ्यो नमस्ते रूपेभ्यः स्वाहा ओम अघोरे एभ्यो तघोरे एभ्यो घोर घोरतरेभ्यः सर्वे एभ्यो नमस्ते रूपेभ्यः स्वाहा ओम अघोरे एभ्यो तघोरे एभ्यो घोर घोरतरेभ्यः सर्वे एभ्यो नमस्ते रूपेभ्यः स्वाहा ओम अघोरे एभ्यो तघोरे एभ्यो घोर घोरतरेभ्यः सर्वे एभ्यो नमस्ते रूपेभ्यः स्वाहा ओम अघोरे एभ्यो तघोरे एभ्यो घोर घोरतरेभ्यः सर्वे एभ्यो नमस्ते रूपेभ्यः स्वाहा ओम अघोरे एभ्यो तघोरे एभ्यो घोर घोरतरेभ्यः सर्वे एभ्यो नमस्ते रूपेभ्यः स्वाहा ओम अघोरे एभ्यो तघोरे एभ्यो घोर घोरतरेभ्यः सर्वे एभ्यो नमस्ते रूपेभ्यः स्वाहा ओम अघोरे एभ्यो तघोरे एभ्यो घोर घोरतरेभ्यः सर्वे एभ्यो स्वाहा